एकम अवच्छेदकम आधारम अपेक्षाम उपादाय एव भवति। प्राक इति चेत् सर्वत्रापि प्राक् वर्तते, किमपेक्षया प्राक्। अतः एकं स्थानविशेषं विहाय दिग् इति व्यवहारः न भवति। स्थानविशेष आधारित अपेक्षाम् अनुसृत्य एव दिग्व्यवहारः इत्यर्थः। का दिक्? एषा पूर्वादिक्, एषा पश्चिमादिक्, एवं रूपेणैव वक्तव्यं भवति। अतः अवच्छेदकम् एकं स्थानविशेषम् एकम् उपाधिं विहाय दिगिति व्यवहारः न भवति, तदन्तरेण तद्विना इत्यर्थः। गतम् अग्र द्विचन्द्रज्ञानादौ पडिय ज्ञानादौ हेतुर्भवति द्विचन्द्रज्ञानादापि अङ्गुल्यवष्टम्भतिमिरादिभिः नायन तेजो गतिभेदेन। द्विचन्द्रज्ञानं कुत्र भवति? यतचक्षुषः अवष्टम्भः भवति, एवं रूपेण किञ्चिदिव एवं वा एवं वा किमपि कुर्मः, तदानीं द्विपुरुषज्ञानं द्विचन्द्रज्ञानम् उभयं भवति, किमपि वा तो तत्र अङ्गुल्यवष्टम्भः क्रियते चेत् नयनरश्मयः भिन्नाः भवन्ति, नयनरश्मिभेदेन तत्र द्वयोः बिम्बयोः ग्रहणम्। अतः नायन रश्मिभेदेन तत्र कारणमपि एकं, चक्षुषः अवष्टम्भः भवति चेत् तिमिरादिकं भवति, किञ्चिदिव प्रकाशाभावः, यत्र प्रकाशाभावः तत्र ईषत् प्रकाशाभावः, तत्र अस्य चक्षुषः नायनरश्मयाः स्वीयां गतिं भेदयन्ति। रश्मीनां गतिभेदेन बिम्बद्वयग्रहणमिव आभाति। तत्र पश्यतु, नायनरश्मिभेदेन द्वयोः बिम्बयोः ग्रहणं, वस्तुतः विषयस्य ग्रहणं नायनरश्मयः एव कुर्वन्ति खलु। रश्मयः तत्र वस्तु प्राप्य तं प्रकाशयति। रश्मयः अधिकाः भवन्ति चेत्, भिन्नाः भवन्ति चेत् तत्र विषयाणामपि भेदः भवति। वस्तुतः विद्यमानः विषयः एक एव, परन्तु गतिभेदेन एषा सामग्री अपि गृह्णाति, सापि सामग्री गृह्णाति, सामग्रीद्वयं विषयद्वयं गृह्णाति खलु। अहमपि भवन्तं पश्यामि, भवान् अपि तं पश्यति, भवत्कृते अपि तस्य प्रत्यक्षता भवति, मत्कृते अपि प्रत्यक्षता भवति, मत्कृते प्रत्यक्षता मत्सामग्र्या, भवत्कृते प्रत्यक्षता भवत्सामग्र्या, मत्समीपे एव सामग्रीद्वयं, रश्मयः गतिभेदेन भिन्नाः भवन्ति, रश्मिरूपसामग्रीभेदेन विषयद्वयोः विषयद्वयस्य ग्रहणं, द्वयोः अपि विषयोः विषययोः ग्रहणमिव। सामग्री एषा सामग्री, एका सामग्री अपि तं गृह्णाति, द्वितीया अपि तं सामग्री तं गृह्णाति, विषयं गृह्णाति। अतः
द्विचंद्रज्ञानम द्विपुरुषज्ञानम इत्यादिकं भवति। पुरतः विद्यमान पुस्तकम् एकमेव भवति चेदपि चक्षुर्लवष्टम्भेन नायन रश्मि गतिभेदः भवति, सामग्रीभेदेन पुस्तकद्वयस्य ग्रहणं भवति। सामग्रीभेदः अभूत्, रश्मिगतिभेदः अभूत्, रश्मिभेदः जातः, अतः विषयद्वयग्रहणं। द्विचन्द्रः पुस्तकद्वयं द्वौ मनुष्यौ इत्येवं रूपेण या प्रतीतिः अभूत्, सा प्रतीतिः तु सत्या एव खलु। ज्ञानं तु सत्यं। ज्ञानं किमर्थं सत्यम् इति चेत् ज्ञाने यस्य विषयस्य भानमभूत् तत् सत्यं। सो ज्ञाने भातस्य विषयस्य सत्यत्वात् यथार्थत्वम्। अनन्तरं द्वयोः चन्द्रयोः प्राप्तिः न भवति। सो अप्राप्त्या अनुपलब्ध्या प्रवृत्तिबाधाः जायते, अतः तत्र भ्रमः इति व्यवहारः। द्विचन्द्रज्ञानादव ज्ञानादावपि अङ्गुल्यवष्टम्भतिमिरादिभिः नायनतेजोगतिभेदेन नयनगतं नायनं नायनगतरश्मयः तद्गतिभेदेन सामग्रीभेदात् सामग्रीद्वयं रश्मिद्वयं विषयद्वयं गृह्णाति। अन्योन्यनिरपेक्षं गतिद्वयं रश्मयोः परस्परम् अपेक्षां विना पृथक् पृथक् तमपि गृह्णाति तमपि गृह्णाति। यथा भवानपि तत् पुस्तकं पश्यति, सोपि तत् पुस्तकं पश्यति, अवगच्छति, ग्रहणं करोति, तथा रश्मिद्वयमपि पृथक् पृथक् विना अपेक्षा गृह्णाति, ग्रहणं करोति। अतः तत्र द्विचन्द्रज्ञानहेतुः सामग्रीद्वयम्, अतः विषययोः द्वयोः अपि ग्रहणम्। एतत् मिथ्याभूतम् इति कथं वा वक्तुं शक्यते? भ्रमः इति कथं वक्तुं शक्यते? यथार्थः एव। प्रवृत्तिबाधात् भ्रम इति व्यवहारः। ज्ञानं तु सत्यं, ज्ञानं यथार्थम्, ज्ञानम् अयथार्थमिति वक्तुं न शक्यते। भ्रम इति व्यवहारः अस्ति विषयस्य अनुपलब्ध्या, विषयस्य अनुपलब्धिः तदनन्तरकालिकी खलु। अतः ज्ञानविषयस्य सत्यत्वात् यथार्थत्वम्, अतः यथार्थं सर्वविज्ञानम्। सामग्रीद्वयं पारमार्थिकम्, सामग्रीद्वयं मिथ्या वा? न मिथ्या, अयथार्था न। यतोहि चक्षुषः अवष्टम्भेन तिमिरप्रवेशेन तत्र नायनरश्मिषु गतिभेदः भवति। एवं कुर्मः चेत् तो एतादृशसामग्रीद्वयपरिकल्पने एवं रूपेण द्विचन्द्रज्ञानम्, अन्यथा तु न भवति। चक्षुष्यवष्टम्भं न कुर्वन्ति चेदपि केषाञ्चित् कृते द्वौ लिखेगा, तत्रापि या कापि व्याधि वा अन्यद्वा किमपि कारणमेव, अन्यथा तु न भवति खलु। तत्र सा एव सामग्री, तत्कारणेन तत्र चक्षुषोः गतिभेदः भवति, रश्मीनां गतिभेदः भवति, रश्मिद्वयं विषयद्वयं गृह्णाति। अतः सामग्री अपि
मिथ्या न अयथार्थ न यथार्थ परमार्थ। अतः सामग्र्याः अपि परमार्थत्वात्। पश्यतु सामग्रीद्वयं पारमार्थिकं मिथ्याभूतं न पूर्णरूपेण तदपि अस्ति विद्यमानत्वादेव भवति। मृद्रूपं कारणं वर्तते चेदेव खलु घटः भवति। मृद्रूपस्य कारणस्यापि पारमार्थिकत्वम् अङ्गीकर्तव्यं, तदानीमेव घटस्य पारमार्थिकत्वं। घटः अस्ति तद्विषयकव्यवहारः भवति, तदुपादाने प्रवृत्तिर्भवति, तर्हि घटस्य कारणभूता मृदपि स्यादेव। अतः सा मृत् अपि यथार्था इत्यर्थः। तेन द्विचन्द्रज्ञानं भवति। सामग्रीद्वयं पारमार्थिकं, पारमार्थिकेन तेन सामग्रीद्वयेन ज्ञानद्वयं द्विचन्द्रज्ञानं भवति इत्यर्थः। अतः सर्वं विज्ञानं सत्यम्, सर्वं विज्ञानं सत्यं सविशेषविषयञ्च। निखिलं विज्ञानं सत्यम्, असत्यम् इत्याकारकं ज्ञानं नास्त्येव। भ्रमात्मकमपि ज्ञानं सत्यं यथार्थम्। अयथार्थः इति व्यवहारः अनुपलब्ध्या बाधेन भवति, अनन्तरं भवति इत्यर्थः। पूर्वमेव विषयज्ञानस्य सत्यत्वम् इदानीम् उक्तं, तत्पूर्वमेव निखिलं सविशेषमिति तु प्रोक्तं। निर्विशेषवस्तुनः अग्रहणात् अनुपलब्धेश्च। अग्रहण क्यों, ग्रहण क्यों नहीं होगा, ग्रहणं किमर्थं न भवति, उपलब्धिर्नास्ति, तादृशं निर्विशेषं वस्तु एव नास्ति, निर्विशेषं भवितुमेव नार्हति, सर्वं सविशेषं, विशेषणविशिष्टमेव भवति। अतः नैयायिकैः उच्यमानमपि निर्विकल्पकम् इत्याकारकं प्रत्यक्षम् अस्माभिः नाङ्गीक्रियते, तदपि सविशेषविषयमेव। प्रथमपिण्डग्रहणं निर्विकल्पकम् इत्येवं रूपेण वक्तुं शक्यते। अधिकरूपेण प्रथमपिण्डे पिण्डदर्शने एव विशेषणानाम् अवगतिर्न भवति, पूर्णपरिज्ञानं न भवति। मन्दं मन्दं द्वितीयादिज्ञानादिना तस्य विषयस्य स्पष्टता भवति। एवमेव खलु सर्वस्यापि विषयस्य उपपाद्यमानस्य प्रथमवारं तु स्पष्टं न भवति, द्वितीयवारं तृतीयवारं, प्रथमग्रहणवेलायां तु आपाततः परिज्ञानं भवति। द्वित्रि उदाहरणानि, अत्र तु उपदश उदाहरणानि, इदानीं तु स्पष्टं, पुनः तत्र विप्रतिपत्तिर्न जायते, अन्यथा प्रतिपत्तिरपि न जायते। एतस्मिन् विषये अस्माकीनः सिद्धान्तः एषः इति उपपादयितुं शक्यते। उपपादयितुं शक्यते इति चेत् जानाति इत्येव अर्थः। जानाति इति चेत् तर्हि पूर्णरूपेण सप्रकारं जानाति इत्यर्थः। निष्प्रकारं तु अवगन्तुमेव न शक्यते। प्रकाररहितस्य अवगमनमेव अशक्यं प्रकाररहितस्य अभावात्। निर्विशेषं वस्तु नास्त्येव, अतः निर्विशेषज्ञानं तु सर्वथा न भवितुमर्हति। अतः परं ब्रह्म निर्विशेषं निर्गुणं निरञ्जनम् इत्यादिरूपेण उपपाद्यमानं तु सर्वथा भवितुमेव नार्हति इत्यर्थः। सर्वं सविशेषमेव। अतः सर्वं विज्ञानं सत्यं सविशेषविषयश्च निर्विशेषवस्तुनः अग्रहणात्। अभिपड़ी यथार्थं सर्वविज्ञानं इति वेदविदां मतम्।
असख्यातिवादिनो निरस्य सख्यातिपक्षस्वीकारात् सख्यातिर्नाम ज्ञानविषयस्य सत्यत्वं तर्हि भ्रमत्वं कथमिति चेत् विषयव्यवहारवादात् भ्रमत्वं तदुपवादयामः पञ्चीकरणप्रक्रियया पृथिव्यादिषु सर्वत्र सर्वभूतानां विद्यमानत्वात् अत एव शुक्तिकायां रजतांशस्य विद्यमानत्वात् ज्ञानविषयस्य सत्यत्वं तत्र रजतांशस्य स्वल्पत्वान्न व्यवहार इति तद्बाधात् तज्ज्ञानं भ्रमः शुक्त्यंश भूयस्वज्ञानात् भ्रमनिवृत्तिः स्वप्नादिज्ञानं तु सत्यमेव तत्तत्पुरुषानुभाव्यतया तत्तत्कालावसानान् रथादीन् परमपुरुषस्य जतीति श्रुत्यावगम्यते पीतशङ्ख इत्यादौ नयनवर्तिपित्तद्रव्यसम्भिन्नानायनरश्मयशङ्कादिभिः संयुज्यन्ते तत्र पित्तगतपीतिमाभिभूतशुक्कगतशुक्लिमा न गृह्यते अतः सुवर्णानुलिप्तशङ्खात् पीतशङ्ख इति प्रतीयते सूक्ष्मत्वात् पीतिमा स्वनयनवर्ति स्वयननिष्क्रान्ततया स्वेनैव गृह्यते न त्वन्यैः जपाकुसुम समीपवर्ति स्फटिकमणिरपि रक्त इति गृह्यते तज्ज्ञानं सत्यमेव मरीचिकायां जलज्ञानमपि पञ्चीकरणप्रक्रियया पूर्वोक्तवदुपपद्यते पञ्चीकरणप्रक्रिया तु उत्तरेऽत्र वक्ष्यते दिग्भ्रमोऽपि तथैव दिशि दिगन्तरस्य विद्यमानत्वात् अवच्छेदकमन्तरेण दिगिदित्वव्यान्तरानङ्गीकाराच्च अलादचक्रादौ तु अतिशीघ्र्यात् तदन्तरालग्रहणात् तद्देशसंयुक्त तत्तद्वस्तुन एव चक्राकारेण ग्रहणं तदपि सत्यमेव दर्पणादिशुर्यमुखादिप्रतीतिरपि यथार्था दर्पणादिप्रतिहतकतयो नायनरश्मयो दर्पणादिजमुखादिगृह्णन्ति तत्राप्यतिशैक्यात् तदन्तरालग्रहणात् तथा प्रतीतिः द्विचन्द्रज्ञानादावप्यङ्गुल्यवष्टम्बतिमिरारिभिः नायनतेजोगतिभेदेन सामग्रीभेदात् सामग्रीद्वयमन्योन्यनिरपेक्षं द्विचन्द्रग्रहणहेतुर्भवति तेन द्विचन्द्रज्ञानं भवति अतः सर्वं विज्ञानं सत्यं सविशेषविषयं च निर्विशेषवस्तुनो ग्रहणात् इदानीं मूलं पठन्तु एवं भूतं प्रत्यक्षं प्रथमतो भेदविशिष्टमेव गृह्णाति पुनः निर्विकल्पकप्रत्यक्षे यत् प्रथमपिण्डग्रहणं भवति तत् प्रथमपिण्डग्रहणमपि सविशेषविषयमेव भेदसहितस्यैव ग्रहणम् अभेदस्य ग्रहणं न भवति इतः पूर्वं कदापि इदं वस्तु नालोकितम् इदमिदानीं प्रथमवारं पश्यति तदेव प्रथमपिण्डग्रहणं प्रथमवारम् अस्य पिण्डस्य ग्रहणं चक्षुषा एतत् सदृशमपि किमपि वस्तु नालोकितम् इदमिदानीम् आलोक्यते एतादृशम् एकं वस्तु तदानीं तु वक्ति इदं किञ्चिद्वस्तु अत्र अस्ति तत् किमिति अनन्तरं प्रश्नः इदमस्ति किञ्चिद्वस्तु इदं किञ्चित् तत्र कस्यापि विशेषणस्य ग्रहणं न भवति इत्येवं रूपेण पूर्वपक्षिणाम् आशयः
सर्वप्रथमं कस्य विशेषणस्य ग्रहणं कुर्यात् सः इदं किञ्चित् यः कुच्छिज्जः। अतः प्रथमपिण्डग्रहणे निर्विशेषस्यैव वस्तुनः ग्रहणं विशेषरहितस्य प्रकाररहितस्य ग्रहणं यदा च द्वितीयवारं पश्यते तदानीं किञ्चिदिव आकारे स्पष्टता, तृतीयवारं तत्रत्य शब्दानां दर्शनं तत्किमिति आलोकनं किञ्चित् निरूपणं पार्श्वे मेन्युवल् अस्ति चेत् तत् पश्यति, तदाधारेण इदम् एकं सोनी रेकार्डर् इत्येवं रूपेण निश्चितम्। एतत् द्वितीय तृतीय चतुर्थवारादिषु एवं रूपेण परिज्ञानं परामर्शः स्पष्टता च भवति। द्वितीयादिपिण्डग्रहणे एव विशेषणस्य ग्रहणं, प्रथमपिण्डग्रहणे तु विशेषणस्य ग्रहणमेव न भवति इति एतेषाम् आशयः। परन्तु वयं विशिष्टाद्वैतिनः तन्नाङ्गीकुर्मः। किमर्थं नाङ्गीकुर्मः इति चेत् एवं भवितुमेव नार्हति। अतः इदं किञ्चित् इति ग्रहणवेलायामपि किञ्चित्वविशेषणं वा तत्र गृहीतमेव भवति। भवान् तत्रत्यं विशेषणं गृहीतवान् इत्येवं रूपेण कदाचित् परिज्ञानरहितः भवेत्, न ज्ञातवान् भवेत्, परन्तु भवता गृहीतम्। किञ्चित् सूक्ष्मया ईक्षिकया विचार्यते चेत् ज्ञायते। विशेषणरहितस्य ग्रहणं वा कथं स्यात्? इदं किञ्चिद्वस्तु इति उक्तं खलु, इदं किञ्चिद्वस्तु, किञ्चित्त्वं वस्तुत्वं तत्र विहितम्। अवस्तु तु नास्ति वस्तु खलु। अपरम् एतत् पार्श्वे विद्यमानेभ्यः अन्येभ्यः पदार्थेभ्यः एतस्मिन् कश्चन भेदः गृहीतः खलु, अत एव इदं किञ्चित् इति वक्ति। पुस्तकं तु इदं किञ्चित् इति नोक्तम्। पुस्तकात् भिन्नरूपेण अपि प्रथमपिण्डग्रहणे एव अभूत्। गर्भात् समुपजातः नूतनः शिशुः अपि स्वस्मात् भिन्नमेव भिन्नामेव तां मातरम् आलोक्य किञ्चिदिव परिज्ञानवान् भवति। स्वस्मात् भिन्नमालोक इति खलु, तादृशं किञ्चित् विचित्रं पश्यति। अद्यावधि जलस्रावकूपरूपेण विद्यमाने तस्मिन्नेव गर्भाशये सः वर्तुलाकारेण आसीत्, तत्र यत्किमपि समायाति तदेव भोगरूपेण स्वीकुर्वन् तत्रैव आसीत्। इदानीं किञ्चिदिव विशालक्षेत्रं समुपलब्धं, तत्र किञ्चित् वैचित्र्यं पश्यति, अन्यत् पश्यति। स्वस्मात् भेदं स्वक्षेत्रात् स्वस्थानात् भेदं किमपि आलोकयति खलु, अत एव खलु क्षणाभ्यन्तरे रोदनमपि आरब्धं भवति। यदि भेदमेव न पश्यति न गृह्णाति तर्हि ज्ञानं वा कथम्? अतः प्रथमज्ञानमपि भेदविशिष्टमेव भवति। नाम इदं वस्तु इदं प्रथमतया आलोकितं तदानीमपि एतत् पार्श्वे विद्यमानात् पदार्थात् अस्मिन् भेदं गृह्णाति, अत एव इदं किञ्चित् इति वक्ति। तत्तु तत् पार्श्वस्थं वस्तु, अतः तादृशं निर्विशेषविषयग्रहणरूपं निर्विकल्पकं प्रथमपिण्डग्रहणं सर्वथा न भवितुमर्हति इत्येतत् स्पष्टयितुं वक्ति। प्रथमपिण्डग्रहणे अपि भेदविशिष्टस्यैव ग्रहणं तावद् एवं भूतं प्रत्यक्षं पूर्वम् अस्माभिः यत् प्रत्यक्षम् उपपादितं स्पष्टरूपेण किमिति इन्द्रियार्थसन्निकर्षोत्पन्नमिति तैरुच्यमानं
किमित्युक्तम् अत्र प्रत्यक्षस्य परिलक्षणम् किन्नाम प्रत्यक्षम् नैयायिकानां लक्षणम् अत्र सत्प्रत्यव नै यथावस्थित किमित्युक्तम् साक्षात्कारिरूपं यत् इदानीं पूर्वं प्रोक्तं प्रत्यक्षं मिथ्याकारकं तत्प्रत्यक्षं प्रथमतः एव सर्वप्रथममेव भेदविशिष्टमेव गृह्णाति अन्येभ्यः पदार्थेभ्यः भिन्नमेव एनं ग्राहयति मार्गांतरम नास्त्येव किसी ने कुछ भी चीज का दर्शन कभी भी किया हो कुछ भी नया हो तदानीमपि तस्य ग्रहणं भेद विशिष्टस्यैव भवितुम् अर्हति भेद इति व्यवहारे तु प्रतियोग्यपेक्षा न तु स्वरूपेण भेदः इति चेत् कस्मात् भेदः पुस्तकात् भेदः यद् अवगतं वस्तु तस्मात् भेदः न्यूनाद्न्यूनं स्वस्मात् तु भिन्नं तद् गृह्णाति तो स्वाम् अपेक्ष्य तत्र भेदं गृह्णाति भेद इति ग्रहणे भेदस्य ग्रहणे प्रतियोगिनः अपेक्षा न तु वस्तुनः अपेक्षा अतः एकस्य भेदस्य वा विशेषस्य विशेषणस्य प्रकारस्य ग्रहणं तु अस्त्येव खलु तत्तु अनिवार्यम् इत्यर्थः अतः निर्विशेषवस्तुनः ग्रहणं किमर्थं न भवति इत्येतत् उपपादयितुम् अयं प्रयासः भेदविशिष्टमेव गृह्णाति भेदस्य ग्रहणे अस्य वस्तुनः अपि अपेक्षा नास्ति प्रतियोगिनः अपेक्षा अन्यस्य वस्तुनः न तु स्वरूपेण अस्य स्वरूपावगतिः पूर्णरूपेण भवति चेदेव भेदः इति न इदं किञ्चित् वस्तु इति ग्राह्यं चेत् एतस्मिन् अन्येषां भेदः गृहीतः स्यात् अन्यपदार्थभेदः ग्राह्यः चेत् अन्यपदार्थरूपेण विद्यमानस्य प्रतियोगिनः एव प्रतीतिः अपेक्षिता अतः प्रतियोग्यपेक्षा न तु स्वरूपेण अतः अस्य ग्रहणाय वस्तुनः ग्रहणाय तद्भिन्नानां पदार्थानाम् अपेक्षा तद्भिन्नग्रहणस्य एतत् स्वरूपरूपेण विद्यमानस्य वस्तुनः अपेक्षा इति परस्परम् अन्योन्याश्रयः दोषः अपि नास्ति एवञ्चेत् अस्य ग्रहणार्थं तत्पार्श्वे विद्यमानानां सर्वेषां पदार्थानां ज्ञानम् आवश्यकम् सर्वपदार्थज्ञानार्थं तु एतद् वस्तुनः अपेक्षा वर्तते इति परस्परम् आश्रयः दोषः वा इति चेत् न एवं भेदग्रहणार्थं केवलं प्रतियोग्यपेक्षा न स्वरूपेण अतः तत्र भेदग्रहणं विद्याकारकं तु अनिवार्यरूपेण भवत्येव न भवति चेत् तस्य कृते ज्ञाने प्रवृत्तिः अपि न भवति ग्रहण कर रहा है किसका ग्रहण इसका ग्रहण इसका मीन्स इसका ग्रहण ऐसा बोल दिया समझ लिया तो अन्येषां न इति तु ज्ञातमेव अन्य भेद सहितस्यैव तस्य ग्रहणं भवति इत्यर्थः अतः अन्योन्याश्रयोऽपि नास्ति एतस्य ग्रहणार्थम् एतस्य ग्रहणम् एतस्य ग्रहणार्थम् एतद्ग्रहणम् इति परस्परापेक्षा एतस्य वस्तुनः ग्रहणार्थम् एतद्वस्तुनि विद्यमानधर्मस्य अपेक्षा एतद्वस्तुनि विद्यमानधर्मस्य ग्रहणार्थं तत्र विद्यमानस्य धर्मस्य अपेक्षा
तत्र धर्मस्य ग्रहणार्थं तदंतर्गत धर्मस्य अपेक्षा इत्यपि नास्ति। उपरि उपरि अपेक्षा अपि नास्ति, परस्पर अपेक्षा अपि नास्ति भेदग्रहणे। अतः दोषरहितत्वेन रूपेणैव भेदस्यैव ग्रहणं प्रथमपिण्डग्रहणे अपि भवत्येव। अतः निर्विशेषं वस्तु इत्याकारकं यत् भवद्भिरुपपाद्यते तत्र प्रमाणमेव नोपलभामहे, तद् भवितुमेव नार्हति, तदुपलभ्यते अपि न, तदस्त्यपि न इत्यतः तन्नास्ति अतः नोपलभ्यते, नोपलभ्यते अतः न प्रतीयते इत्यर्थः। भवताम् एतत् निर्विशेषवस्तु वस्तुनः स्थित्युपपादनं सर्वथा असङ्गतं भवति इति तात्पर्यम्। एवं भूतं प्रत्यक्षं प्रथमतो भेदविशिष्टमेव गृह्णाति, भेद इति व्यवहारे तु प्रतियोग्यपेक्षा न तु स्वरूपेण, तेनानवस्थान्योन्याश्रयदोषोऽपि नास्ति, उपरि उपरि अपेक्षानवस्था परस्परापेक्षान्योन्याश्रयः ननु